सुमुखाय नमः ॐ एकदन्ताय नमः ॐ लम्बोधराय नमः ॐ गजमुखाय नमः णाधीशाय नमः ओ विनायकाय नमः ओ वक्रतुण्डाय नमः ओ भालचन्द्राय नमः ण्डाय नमः ओ वटवे नमः ओ विकटाय नमः ओ सर्वेश्वराय नमः सुनवे नमः ॐ उमापुत्राय नमः ॐ चतुर्होत्रे नमः ॐ सुराग्रजाय नमः सुर्पकर्णाय नमः ॐ सिद्धिविनायकाय नमः ॐ गुहाग्रजाय नमः ॐ कपिला